अथ श्रीलक्ष्मीसूक्तम्। पद्मानने पद्मऊरु पद्माक्षी पद्मसंभवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने धनं मे जुहतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्रधनं धान्यं हस्तस्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु माम्। धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते। वैनतेय सोमं पिबतु वृत्तः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा। वर्षन्तु ते विभावरी दिवो अभ्रर्षविद्युतः रोहन्तु सर्वबीजान्यः ब्रह्मद्दिशो जहि। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तदपादपद्मं मयि सन्निधस्व। या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरा वर्तनाभिः स्तनवरनमिता शुभ्रवस्तोत्तरीया। लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः हेमकुम्भैः नित्यं सा पद्महस्ता मो वसतु गृहे सर्वमाङ्गल्ययुक्ता। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां। श्रीमनमन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशौपासमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं तां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्ध्यमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णोः प्रियसखीं देवीं नमाम्यच्युतवल्लभां। महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। आनन्दः कर्दमः श्रीदश्चिक्लीत इति विश्रुतः ऋषयः श्रियः पुत्राश्च श्रीदेवी देवतामतः स्वयं श्रीरेव देवताः। चन्द्रभां लक्ष्मीमीशानां सूर्यभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे। श्रीवरचस्वम् आयुष्यम् आरोग्यम् आविदात् पवमानं मह्यते। धनं धान्यं पशुं बहुपुत्रलाभं सत्संवत्सरं दीर्घमायुः। ॐ शान्तिः शान्तिः शान्तिः। महालक्ष्म्यै नमो नमः।